अथ द्वितीयोऽध्यायः। सांख्ययोगः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णकुलेक्षणम् विषीदन्तम् इदं वाक्यम् उवाच मधुसूदन। श्रीभगवानुवाच कूटस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुस्तम् अश्वर्ग्यम् अकीर्तिकरम् अर्जुन। क्लैभमास्मागमः पार्थ नैतद्वै उपापद्यते। शूद्रं हृदयदौर्बल्यं त्वक्तवोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्ममहं सांख्य द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भक्ष्याम् अपि लोके। हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीव भोगान् रुधिरप्रदिग्धान्। न चैतद्विद्मः कतरन्नो गरीयो यद्वजेमा यदीव नो जयेयुः। यान् एव हत्वा न जीविष्यमस्तेव स्थितः प्रमुखे धार्तराष्ट्रः। कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वं धर्मसमुत्थचेतः। यच्छ्रेयस्यां निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमां त्वं प्रपन्नम्। न हि प्रपश्यामि ममापनुद्य यच्चोकमुच्छोषणम् इन्द्रियाणाम् अव्याप्य भूमा असम्पन्नं ऋद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच एवमुक्ता ऋषिकेशं गुडाकेशः परन्तप न योत्स्यायति गोविन्दम् उक्त्वा तूष्णीं बाहुवाह। तम् उवाच ऋषिकेश प्रहसन् इव भारत सेनायोरुभयोर्मध्ये विषिदन्तम् इदं वचः। श्रीभगवानुवाच अशोच्यानन्वाशोचस्त्वं प्रज्ञावादांश्च भाससे गतासु न गतासूंश्च
नानुशोचन्ति पण्डिताः न तौ एवाहं जातु नासं न त्वं नेमि जनाधिपाः न चैव न भविष्यामः सर्वे वयम् अतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ति धीरस्तत्र न मुह्यति मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदः आगमापायिनो नित्यास्तां तितिक्षस्व भारत यं हि न व्यथायन्ति इति पुरुषं पुरुषर्भसभ समं दुःखसुखं धीरं सोऽमृतत्वाय कल्पते नासतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्तौ अनायोस्तत्त्वदर्शिभिः अभिनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशम् अव्ययस्यास्य न कश्चित् कर्तुम् अर्हति अन्तवन्त इमे देहा नित्यस्योक्तः शरीरिणः अनाशिनो प्रमेयस्य तस्मात् युध्यस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हरम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते मृजयत्येव कदाचित् नायं भूत्वा भवितव्यो न भूयात् अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं या एनम् अजम् अव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वाशंसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्ति आपो न शोच्यति मारुतः अच्छेद्योऽयं मदायोऽयम् अक्लेद्यो सोऽस्य एव च नित्यः सर्वगतः स्थाणुर् अचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् अच्यते तस्मादेवं विदित्वैनं नानुशोचितुम् अर्हसि अथ चैनं नित्यजातं नित्यं वा
जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्मात् परिहार्येत्रे न त्वं शोचितुम् अर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि नान्येव तत्र का परिव्यना आश्चर्यवत् पश्यति काश्चिदिनम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवच्चैनम् अन्यः शृणोति श्रुत्वापि एनं वेद न चैव कश्चित् देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुम् अर्हसि स्वधर्मम् अपि चापेक्ष्य न विकम्पितुम् अर्हसि धर्म्यार्थी युद्धश्रेयोऽन्यः क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारम् अपावृतम् सुखिनः क्षत्रियाः पार्थ लभन्ते युध्यम् ईदृशम् अथ चेत्त्वम् इमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापम् अवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययम् सम्भाविष्यस्य चाकीर्ति मरणात् अतिरिच्यते भयाद्रणादुपरन्तं मंस्यन्ते त्वं महारथः येषां च त्वं बहुमातो भूत्वा यास्यसि लाघवम् अवाच्य वदांश्च बहुन् वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्यसि स्वर्गं जित्वा वा भोक्ष्यसे महिम् तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समाकृत्वा लाभालाभौ जयाजयौ तथा युद्धाय युज्यस्व नैवं पापम् अवाप्स्यसि एषा ते विहिता सांख्ये बुद्धिर्योगे तौ इमां शृणु बुद्धया युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि निःविक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् ववस्यात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखा है अनन्ताश्च बुद्धयो व्यवसायिनः यम् इमां पुष्पितां वचं प्रवर्तन्ते
वेदावादरताः पार्थ नान्य अस्तीति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदम् क्रियाविशेषा बहुला भोगैश्वर्या गतिं प्रति भोगैश्वर्य प्रसक्तानां तया परिहृतचेतसा व्यावस्यात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्या विषया वेद निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उडापाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजन्नातः कर्माणि एवाधिकरस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर् मा ते सङ्गोऽस्तो अकर्मणि योगस्थितः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्या समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगं धनञ्जय बुद्धौ शरणं मन्विच्छ कृपणा फलहेतवः बुद्धियुक्तो जहातिथः उभयेषु कृता दुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मासु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जनं बन्ध विनिर्मुक्तः पदं गच्छन्ति अनामयम् यदा ते मोहकलिलं बुद्धिर्व्यातितरिष्यति तदा गन्तसि निर्विघ्नं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्नते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगम् अवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितादिह किं प्रभासित किम् आसित व्रजित किम् श्रीभगवान् उवाच प्रजाहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मनि एवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेषु अनुद्विग्नमनः सुखेषु विगतस्पृहः
वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते। यः सर्वत्रानभीष्णेशः तत्तत्प्राप्य शुभाशुभम् नाभिनन्दति न द्वेष्यति तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कूर्मोऽङ्गानिव सर्वशः इन्द्रियाणीन्द्रियार्थभ्यास् तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यापि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि परमार्थिनि हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वासेहि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधः विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषविमुक्तस्तु विषयान् इन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादम् अधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचित्तसो ह्यासु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्ति अशान्तस्य कूटः सुखम्। इन्द्रियाणां हि चरतां यन्मनो नुविद्यते तत् अस्य हरति प्रज्ञां वायुर्नावम् इवाम्भसि। तस्माद् यस्य महाभावो निकृतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागर्ति संयामि यस्यां जागृति भूतानि सा निशा पश्यतो मुनिः। आपूर्यमानम् अचलाप्रतिष्ठं समुद्रम् आपः प्रविशन्ति यद्वत्
विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिम् अधिगच्छति। ईशा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वास्याम् अन्तकालेऽपि ब्रह्मनिर्वाणं ऋच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्ण।